ನಮಸ್ಕಾರ ಬಂಧುಗಳೇ ವೆಂಕಟೇಶ ದೇವರು ನರಸಿಂಹದೇವರ ಒಂದು ಅದ್ಭುತ ಸ್ತೋತ್ರವನ್ನು ಬರೆದಿದ್ದಾರೆ ಆ ಸ್ತೋತ್ರದಿಂದ ಎರಡು ಸಾಲಿನ ಮಂತ್ರವನ್ನು ಇಂದು ನಾವು ಪಾರಾಯಣ ಮಾಡುತ್ತಿದ್ದೇವೆ ಈ ಮಂತ್ರದ ಹೆಸರು ಕಾಮಾಸಿ ಕಾಷ್ಟಕ ಮಂತ್ರ ಈ ಮಂತ್ರದ ಹೆಸರೇ ಹೇಳುವ ಹಾಗೆ ಈ ಮಂತ್ರ ಕಾಮಿತ ಫಲಗಳನ್ನು ಕೊಡುತ್ತದೆ ಜೊತೆಗೆ ದುರಿತಗಳಿಂದ ಪಾರು ಮಾಡುತ್ತದೆ ದುಷ್ಟಶಕ್ತಿಗಳಿಂದ ರಕ್ಷಣೆ ಕೊಡುತ್ತದೆ ಮತ್ತು ಶತ್ರು ಬಾಧೆಯನ್ನು ದೂರ ಮಾಡುತ್ತದೆ ಈ ಮಂತ್ರವನ್ನು ಪ್ರತಿದಿನ ಶ್ರದ್ಧಾಭಕ್ತಿಯಿಂದ ಪಾರಾಯಣ ಅಥವಾ ಶ್ರವಣ ಮಾಡಿದರೆ ಉತ್ತಮ ಸಾಧ್ಯವಾಗದಿದ್ದರೆ ಬುಧವಾರದ ದಿನ ಈ ಮಂತ್ರವನ್ನು ಶ್ರದ್ಧಾಭಕ್ತಿಯಿಂದ ಪಾರಾಯಣ ಅಥವಾ ಶ್ರವಣ ಮಾಡಿ ಇಂದಿನ ಮನೆಮದ್ದು ಹೀಗಿದೆ ವಿಪರೀತ ಕೆಮ್ಮು ಇದ್ದರೆ ಈ ಮನೆಮದ್ದನ್ನು ಉಪಯೋಗಿಸಿ ಅರ್ಧ ಚಮಚ ಅಕ್ಕಿ ಕಾಳು ಒಂದು ಕರಿಮೆಣಸು ಒಂದು ಹಿಡಿ ತುಂಬೆಯ ಚಿಗುರೆಲೆಯನ್ನು ತೆಗೆದುಕೊಳ್ಳಿ ನಂತರ ಈ ಮೂರನ್ನು ಮಿಕ್ಸಿಯಲ್ಲಿ ಹಾಕಿ ಪೇಸ್ಟನ್ನು ತಯಾರಿಸಿ ಈ ಪೇಸ್ಟನ್ನು ಸ್ವಲ್ಪ ಬಿಸಿ ಮಾಡಿ ಇದಕ್ಕೆ ಜೇನುತುಪ್ಪವನ್ನು ಬೆರೆಸಿ ಸೇವಿಸಿ ಈ ರೀತಿ ಐದು ದಿನಗಳ ಕಾಲ ಮಾಡಿದರೆ ಕೆಮ್ಮು ಹಾಗೂ ನೆಗಡಿ ಗುಣಮುಖವಾಗುತ್ತದೆ ಬಂಧುಗಳೇ ನೀವು ಚಾನಲಿಗೆ ಮೊದಲನೇ ಬಾರಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರದ ಬೆಲ್ ಬಟನ್ ಒತ್ತಿ ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ ನೀವು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿದರೆ ನಮಗೂ ಇನ್ನೂ ಹೆಚ್ಚು ವಿಡಿಯೋ ಮಾಡಲು ಸ್ಫೂರ್ತಿ ಸಿಗುತ್ತದೆ ಮತ್ತು ನಿಮಗೂ ನಮ್ಮ ಹೊಸ ವಿಡಿಯೋ ಅಪ್ಲೋಡ್ ಆದ ತಕ್ಷಣವೇ ಸಿಗುತ್ತದೆ ಮಂತ್ರಶ್ರವಣ ಮಾಡುವಾಗ ಕಾಪಾಡಿ ನರಸಿಂಹದೇವ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಬಂತುಗಳೇ ಮಂತ್ರಪಾರಾಯಣವನ್ನು ಶುರು ಮಾಡೋಣ श्रुतीनामुत्तरं भागं वेगवत्याश्च दक्षिणम् कामादधिवसञ्जीया कश्चिदद्भुतकेसरी श्रुतीनामुत्तरं भागं वेगवत्याश्च दक्षिणम् कामादधिवसञ्जीया कश्चिदद्भुतकेसरी श्रुतीनामुत्तरम् भागम् वेगवत्याश्च दक्षिणम् कामादधिवसञ्जीयात् कश्चिदद्भुतकेसरी श्रुतीनामुत्तरम् भागम् वेगवत्याश्च दक्षिणम् कामादधिवसञ्जीयात् कश्चिदद्भुत केसरी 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 श्रुतीनामुत्तरम् भागम् वेगवत्याश्च दक्षिणम् कामादधिवसञ्जीयात् कश्चिदद्भुतकेसरी श्रुतीनामुत्तरम् भागम् वेगवत्याश्च दक्षिणम् कामादधिवसञ्जीयात् कश्चिदद्भुत केसरी श्रुतीनामुत्तरम् भागम् वेगवत्याश्च दक्षिणम् कामादधिवसञ्जीयात् कश्चिदद्भुतकेसरी श्रुतीनामुत्तरम् भागम् वेगवत्याश्च दक्षिणम् कामादधिवसञ्जीयात् कश्चिदद्भुत केसरी श्रुतीनामुत्तरम् भागम् वेगवत्याश्च दक्षिणम् कामादधिवसञ्जीयात् कश्चिदद्भुत केसरी श्रुतीनामुत्तरं भागं वेगवत्याश्च दक्षिणम् कामादधिवसञ्जीयात् कश्चिदद्भुतकेसरी श्रुतीनामुत्तरं भागं वेगवत्याश्च दक्षिणम् कामादधिवसञ्जीयात् कश्चिदद्भुतकेसरी श्रुतीनामुत्तरम् भागम् वेगवत्याश्च दक्षिणम् कामादधिवसञ्जीयात् कश्चिदद्भुत केसरी श्रुतीनामुत्तरम् भागम् वेगवत्याश्च दक्षिणम् कामादधिवसञ्जीयात् कश्चिदद्भुतकेसरी श्रुतीनामुत्तरम् भागम् वेगवत्याश्च दक्षिणम् कामादधिवसञ्जीयात् कश्चिदद्भुत केसरी श्रुतीनामुत्तरम् भागम् वेगवत्याश्च दक्षिणम् कामादधिवसञ्जीयात् कश्चिदद्भुतकेसरी श्रुतीनामुत्तरं भागं वेगवत्याश्च दक्षिणम् कामादधिवसञ्जीयात् कश्चिदद्भुतकेसरी श्रुतीनामुत्तरं भागं वेगवत्याश्च दक्षिणम् कामादधिवसञ्जीयात् कश्चिदद्भुतकेसरी श्रुतीनामुत्तरम् भागम् वेगवत्याश्च दक्षिणम् कामादधिवसञ्जीयात् कश्चिदद्भुत केसरी श्रुतीनामुत्तरम् भागम् वेगवत्याश्च दक्षिणम् कामादधिवसञ्जीयात् कश्चिदद्भुत केसरी श्रुतीनामुत्तरं भागं वेगवत्याश्च दक्षिणम् कामादधिवसञ्जीयात् कश्चिदद्भुतकेसरी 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 श्रुतीनामुत्तरम् भागं वेगवत्याश्च दक्षिणम् कामादधिवसञ्जीयात् कश्चिदद्भुत केसरी श्रुतीनामुत्तरं भागम् वेगवत्याश्च दक्षिणम् कामादधिवसञ्जीयात् कश्चिदद्भुतकेसरी श्रुतीनामुत्तरं भागं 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 वेगवत्याश्च दक्षिणम् कामादधिवसञ्जीयात् कश्चिदद्भुतकेसरी श्रुतीनामुत्तरम् भागम् वेगवत्याश्च दक्षिणम् कामादधिवसञ्जीयात् कश्चिदद्भुतकेसरी श्रुतीनामुत्तरम् भागम् वेगवत्याश्च दक्षिणम् कामादधिवसञ्जीयात् कश्चिदद्भुत केसरी श्रुतीनामुत्तरं भागं वेगवत्याश्च दक्षिणम् कामादधिवसञ्जीयात् कश्चिदद्भुतकेसरी श्रुतीनामुत्तरं भागं वेगवत्याश्च दक्षिणम् कामादधिवसञ्जीयात् कश्चिदद्भुत केसरी श्रुतीनामुत्तरं भागं वेगवत्याश्च दक्षिणम् कामादधिवसञ्जीयात् कश्चिदद्भुतकेसरी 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 श्रुतीनामुत्तरम् भागम् वेगवत्याश्च दक्षिणम् कामादधिवसञ्जीयात् कश्चिदद्भुतकेसरी श्रुतीनामुत्तरम् भागम् वेगवत्याश्च दक्षिणम् कामादधिवसञ्जीयात् कश्चिदद्भुत केसरी श्रुतीनामुत्तरं भागं वेगवत्याश्च दक्षिणम् कामादधिवसञ्जीयात् कश्चिदद्भुतकेसरी श्रुतीनामुत्तरं भागं वेगवत्याश्च दक्षिणम् कामादधिवसञ्जीयात् कश्चिदद्भुतकेसरी श्रुतीनामुत्तरम् भागम् वेगवत्याश्च दक्षिणम् कामादधिवसञ्जीयात् कश्चिदद्भुत केसरी श्रुतीनामुत्तरम् भागम् वेगवत्याश्च दक्षिणम् कामादधिवसञ्जीयात् कश्चिदद्भुत केसरी श्रुतीनामुत्तरम् भागम् वेगवत्याश्च दक्षिणम् कामादधिवसञ्जीयात् कश्चिदद्भुत केसरी श्रुतीनामुत्तरम् भागम् वेगवत्याश्च दक्षिणम् कामादधिवसञ्जीयात् कश्चिदद्भुतकेसरी श्रुतीनामुत्तरम् भागम् वेगवत्याश्च दक्षिणम् कामादधिवसञ्जीयात् कश्चिदद्भुतकेसरी श्रुतीनामुत्तरं भागं वेगवत्याश्च दक्षिणम् कामादधिवसञ्जीयात् कश्चिदद्भुतकेसरी श्रुतीनामुत्तरम् भागम् वेगवत्याश्च दक्षिणम् कामादधिवसञ्जीयात् कश्चिदद्भुत केसरी श्रुतीनामुत्तरम् भागम् वेगवत्याश्च दक्षिणम् कामादधिवसञ्जीयात् कश्चिदद्भुतकेसरी श्रुतीनामुत्तरम् भागम् वेगवत्याश्च दक्षिणम् कामादधिवसञ्जीयात् कश्चिदद्भुत केसरी श्रुतीनामुत्तरम् भागम् वेगवत्याश्च दक्षिणम् कामादधिवसञ्जीयात् कश्चिदद्भुतकेसरी श्रुतीनामुत्तरम् भागम् वेगवत्याश्च दक्षिणम् कामादधिवसञ्जीयात् कश्चिदद्भुत केसरी श्रुतीनामुत्तरम् भागम् वेगवत्याश्च दक्षिणम् कामादधिवसञ्जीयात् कश्चिदद्भुत केसरी श्रुतीनामुत्तरम् भागम् वेगवत्याश्च दक्षिणम् कामादधिवसञ्जीयात् कश्चिदद्भुत केसरी श्रुतीनामुत्तरम् भागम् वेगवत्याश्च दक्षिणम् कामादधिवसञ्जीयात् कश्चिदद्भुतकेसरी श्रुतीनामुत्तरम् भागम् वेगवत्याश्च दक्षिणम् कामादधिवसञ्जीयात् कश्चिदद्भुत केसरी श्रुतीनामुत्तरम् भागम् वेगवत्याश्च दक्षिणम् कामादधिवसञ्जीयात् कश्चिदद्भुतकेसरी श्रुतीनामुत्तरम् भागम् वेगवत्याश्च दक्षिणम् कामादधिवसञ्जीयात् कश्चिदद्भुत श्रुतीनामुत्तरम् भागम् वेगवत्याश्च दक्षिणम् कामादधिवसञ्जीयात् कश्चिदद्भुतकेसरी श्रुतीनामुत्तरं भागं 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 वेगवत्याश्च दक्षिणम् कामादधिवसञ्जीयात् कश्चिदद्भुतकेसरी श्रुतीनामुत्तरम् श्रुती भागं वेगवत्याश्च दक्षिणम् कामादधिवसञ्जीयात् कश्चिदद्भुत केसरी श्रुतीनामुत्तरं भागम् वेगवत्याश्च दक्षिणम् कामादधिवसञ्जीयात् कश्चिदद्भुतकेसरी श्रुतीनामुत्तरं भागं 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 वेगवत्याश्च दक्षिणम् कामादधिवसञ्जीयात् कश्चिदद्भुत केसरी श्रुतीनामुत्तरं भागं वेगवत्याश्च दक्षिणम् कामादधिवसञ्जीयात् कश्चिदद्भुतकेसरी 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 श्रुतीनामुत्तरम् भागम् वेगवत्याश्च दक्षिणम् कामादधिवसञ्जीयात् कश्चिदद्भुतकेसरी श्रुतीनामुत्तरम् भागम् वेगवत्याश्च दक्षिणम् कामादधिवसञ्जीयात् कश्चिदद्भुत केसरी श्रुतीनामुत्तरं भागं वेगवत्याश्च दक्षिणम् कामादधिवसञ्जीयात् कश्चिदद्भुतकेसरी श्रुतीनामुत्तरं भागं वेगवत्याश्च दक्षिणम् कामादधिवसञ्जीयात् कश्चिदद्भुतकेसरी श्रुतीनामुत्तरम् भागम् वेगवत्याश्च दक्षिणम् कामादधिवसञ्जीयात् कश्चिदद्भुत केसरी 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 श्रुतीनामुत्तरम् भागम् वेगवत्याश्च दक्षिणम् कामादधिवसञ्जीयात् कश्चिदद्भुतकेसरी श्रुतीनामुत्तरम् भागम् वेगवत्याश्च दक्षिणम् कामादधिवसञ्जीयात् कश्चिदद्भुत केसरी